సర్వరోగ నివారణ సూర్య పంజర స్తోత్రం వలన కలిగే అద్భుతమైన ప్రయోజనాలు సూర్యుడు ఆరోగ్య ప్రధాత ప్రధాత కర్మ కర్మసాక్షి ప్రత్యక్ష నారాయణుడు సమస్త సూర్యమండలానికి వెలుగును ప్రసాదించే దైవము అటువంటి సూర్యారాధన సమస్త రోగములను హరించి ఆరోగ్యమును అందిస్తుంది అంతే కాకుండా మనకు ఐశ్వర్ ఐశ్వర్యవంతులను కూడా చేస్తుంది సర్వరోగాలు మాయమవ్వాలంటే శ్రీ సూర్యనారాయణ సూర్య పంజర స్తోత్రాన్ని ప్రతినిత్యం ఉదయం పఠించండి వాటి ఫలితాన్ని పొందండి ఓం సూర్యనారాయణ స్వామిని నమ ఓం భాస్కరాయ విద్మహే సహస్రతస్మాయ ధీమహే తన్నోదిత్య ప్రచోదయాలు इञ्जरस्तोत्राणि विन्दम् उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवननेत्रं रत्नरज्जुपमेयं मृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिन्द्यबन्द्यं सुन्दरं विश्वदीपम् ॐ शिखायां भास्कराय नमः ललाटे सूर्याय नमः भ्रूमध्ये भावने नमः कर्णयोः दिवाकराय नमः नासिकायां भानवे नमः नेत्रयोः सवित्रये नमः मुखे भास्कराय नमः ओष्ठयोः पर्जन्याय नमः पादयोः प्रभाकराय नमः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः ॐ हं शां हं सीं हं सूं हं सैं हं सौं हं सः ॐ सत्यतेजोज्वलाज्वालामालिनेमणिकुम्भाया ुं स्वाहा ॐ स्थितिरूपकारणाय पूर्वादिग्भागे मां रक्षतो ब्रह्मतेजोज्ज्वला ज्वालामालिने मणिकुम्भाय हुं फटु स्वाहा ॐ तारकब्रह्मरूपाय परयन्त्र परतन्त्र परमन्त्र सर्वोपद्रवनाशनार्थं दक्षिणदिग्भागे मां रक्षतो ॐ विष्णुतेजोज्वल ज्वालामालिने मणिकुम्भाय हुं फटुस्वाहा ॐ प्रचण्डमार्ताण्ड उग्रतेजोरूपिणे मुकुरवर्णाय तेजोवर्णाय मम सर्वराजस्त्रीपुरुषवशीकरणार्थं पश्चिमदिग्भागे मां रक्षतो ॐ रुद्रतेजोज्वला ज्वालामालिनि मणिकुम्भाय हुं फटुस्वाहा ॐ भवाय रुद्ररूपिणे उत्तरदिग्भागे सर्वमृत्योपनाशमनार्थं मां रक्षतो ॐ अग्नि तेजोज्वला ज्वालामालिनि मणिकुम्भाय हुं फटुस्वाहा ॐ तिमिरतेजसे सर्वरोगनिवारणाय ऊर्ध्वदिग्भागे मां रक्षतो ॐ सर्वतेजो सर्वतेजोज्वालाज्वालामालिने मणिकुम्भाय हों स्वाहा ॐ नमस्कारप्रियाय सूर्यनारायणाय आदिदिग्भागे सर्वाभीष्टसिद्ध्यर्थं मां रक्षतु मार्ताण्डाय नमः भावने नमः हंसाय नमः सूर्याय नमः दिवाकराय नमः तपनाय नमः भास्कराय नमः मां रक्षदो मित्र रवि सूर्य भानुकगपूष हिरण्यगर्भ मारीजादित्य सवित्र भास्करेभ्यो नमः शिरस्थाने मां रक्षतु सूर्यादिनवग्रहेभ्यो नमः ललाटस्थाने मां रक्षतु धराय नमः ध्रुवाय नमः सोमाय नमः अधर्वाय नमः अनिलाय नमः अनलाय नमः प्रत्यूषाय नमः प्रतापाय नमः मूर्तिस्थाने मां रक्षतु वीरभद्राय नमः गिरीशाय नमः शम्भवे नमः अजैकपदेवाय नमः अहिर्बद्धे नमः पिनाकिने नमः भुवनाधीश्वराय नमः दिशान्तिपतये नमः पशुपतये नमः स्थाणवे नमः भवाय नमः ललाटस्थाने मां रक्षतो धात्रे नमः अंसुमते नमः पूष्णे नमः पर्जन्याय नमः विष्णवे नमः नेत्रस्थाने मां रक्षतो अरुणाय नमः सूर्याय नमः इन्द्राय नमः रवये नमः सुवर्णरेतसे नमः यमाय नमः दिवाकराय नमः करस्थाने मां रक्षतु असिताङ्गभैरवाय नमः रुरुभैरवाय नमः चण्डभैरवाय नमः क्रोधभैरवाय नमः उन्मत्तभैरवाय नमः भीषणभैरवाय नमः कालभैरवाय नमः संहारभैरवाय नमः मुखस्थाने मां रक्षतु ब्राह्मण्यै नमः महेश्वर्यै नमः कौमार्यै नमः वैष्णव्यै नमः वराह्यै नमः इन्द्रायै नमः चामुण्डायै नमः कण्ठस्थाने मां रक्षतो इन्द्राय नमः आग्नये नमः यमाय नमः नैऋतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः बाहुस्थाने मां रक्षतो वेषादिध्विशाशिराख्यो नमः हृदयस्थाने मां रक्षतो वज्रायुधाय नमः शक्त्यायुधाय नमः दण्डायुधाय नमः खड्गायुधाय नमः पासायुधाय नमः अङ्कुशायुधाय नमः गधायुधाय नमः त्रिशूलायुधाय नमः पद्मायुधाय नमः चक्रायुधाय नमः कटिस्थाने मां रक्षतो मित्राय नमः दक्षिणहस्ते मां रक्षतो रवये नमः वामहस्ते मां रक्षतो सूर्याय नमः हृदये मां रक्षतो भावने नमः मार्तिस्थाने मां रक्षतो गखाय नमः दक्षिणपादे मां रक्षतो पूष्णे नमः वामपादे मां रक्षतो हिरण्यगर्भाय नमः नाभिस्थाने मां रक्षतु मरीचये नमः कण्ठस्थाने मां रक्षतु आदित्याय नमः दक्षिणक्षुषि मां रक्षतु सवित्रये नमः वामचक्षु मां रक्षतु भास्कराय नमः हस्ते मां रक्षतु आर्काय नमः कवचे मं रक्षत ओं भास्कर विमहे महाद्युतिय धीमहे तो आदि प्रचोदयात सूर्यपंजरस्त्र संपूर्ण